नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र గోవిందనామ సంకీర్తనం గోవింద గోవింద. 91వ దశకము. శ్రీకృష్ణ త్వత్పదోపాసనం అభయతమం బద్ధమిత్యార్థదృష్టేః మర్తస్యార్థస్య మన్యే వ్యపసరతి భయం येन सर्वात्मनैव यत्तावत्त्वत्प्रणीता निह भजनविधि नास्तितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचेद् देवदेवाखिलात्मन्। भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि। जात्यापि हस्वपाका स्त्वयि निहितमनः कर्मवागीन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदाद्विप्रवर्यः। भीतिर्नामद्वितीयात् भवति नम भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्यां माया विद्येतु तस्मिन् पुनरपि न तथा भाति मायादिनादं तं त्वां भक्त्या महत्या सततमनुभजन् नीसभीतिं विजाह्याम्। भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यभाजां श्रेय इव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयन् मम खलु सततं तन्मुखदुन्मिषद्भिः तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखाद्दुन्मिषद्भिः त्वन्माहात्म्या प्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा। श्रेयो मार्गेषु भक्ता वदिक बहुमतिर्जन्म कर्माणि भूयो गायन् क्षेमाणि नामन् यपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यद्धासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम्। भूतान्येतानि भूतात् मम मकमपि सकलं पक्षिमत्स्यान् मृगादीन् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रू नपि यमितमतिः त्वन्मया ज्ञानमानी त्वत्सेवायां हि सिद्ध्येन् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधो पि च भुवनपते यत्नभेदं विनैव। नो मुह्यन् क्षुत्रुडाद्यैः भवसरणिभवैः त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेष्टु तुष्टि व्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नकेन्दोः अधिकशिशिरिते नात्मना संचरेयम्। भूतेष्वेषु त्वदैक्य स्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा द्विट्सु भूयादुपेक्षा अर्चायां वासमर्चा कुतुकमुरुतर श्रद्धया वर्धता मे। त्वत्संसेवी तदापि धृतमुपलभते भक्तलोकोत्तमत्वम्। आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मा वलिविवसगतीन् दुःखजाले क्षिपन्ति। त्वन्मायामाभिभून्मा मयि भुवनपते कल्पते तत्प्रशान्त्यै। त्वत्पदे भक्तिरेवे त्यवददै विभो सिद्धयोगी प्रबुद्धः। दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहमाचर्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथात् युद्भवद्भक्तिभूमा। मायामेनां धरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशया शेषरोगान्। नारायणाखिल गुरो भगवन् नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।